श्रीपरमामये नमः श्रीमद्भगवद्गीता अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः अर्जुन उवाच सन्न्यासस्य महाभाहो सर्वामिच्छामि वेदितुं त्यागस्य च शूदना श्रीभगवानुवाच काम्यानाम् कर्मणां न्यासम् सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागम् प्राहुत्यागं विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतप ज्यमिति चाभरे निश्चयम् शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्रा त्रिविध सम्प्रकीर्तितः यज्ञदानतपःकर्म न त्याजम् कार्यमेव तत् यज्ञो दानं तपश्चैव आवनानि मनीषिणाम् एतान्य तु कर्माणि सङ्गम् त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चयं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म यक्लेशभयात्यये सराधसं त्यागम् नैव त्यागफलं लभे कार्यमित्येव यत्कर्म नियतम् अर्जुना सङ्गम् त्यक्त्वा फलम् चैव सत्यागसात्विको मतः न द्वेष्ट्यकुशलम् कर्म कुशलेनानुषजते त्वसमाविष्टः चिह्नसंशयः यत्त्वम् कर्माण्य शेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यादिनाम् प्रेत्या न तु सन्न्यासिनाम् क्वचित् पञ्चैतानि महाबाहो कारणानि बोधमे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणा अधिष्ठानम् तथा कर्ता करणम् च पृथग् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायम् वा विपरीतम् वा पञ्चैते तस्य हेतवः तत्रैवम् सचिकर्तारम् आत्मानम् केवलम् तु यः पश्यत्य स पश्यति दुर्मतिः र्यस्य न लिप्यते कर्त्वापि सहि माम् लोका न हन्ति न निवर्जते ज्ञानम् ज्ञेयम् परिज्ञाता त्रिविधा कर्म चोदना करणम् कर्म कर्तेति त्रिविधकर्म सङ्ग्रहः ज्ञानम् कर्म च कर्ता च ख्यानि यथा वक्षुणापि सर्वभूतेषु येनैकं भावमं व्ययमीशते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन नानाभावान् पृथग्विधान् सर्वेषु भूतेषु तत् विद्धिराजसं यत्तु कृष्णवदेकस्मिन् काले सक्तमहैतुकम् अत त्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागर्वेश तद्वृतम् कर्म यत्तत्सामुच्यते यत् कामेषु न कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेश्य पौरुषं मोहादारभ्यते कर्म यत्ता ङ्गो नृत्युत्साहमन्दितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफल तेषु लुब्धो हिंसात्मको शुचिः हर्षोहालङ्कर्द राजसपरिकीर्तितः अयुक्तप्राकृतस्तब्धः सशो नैश्रृटि कोलाशः विषादी दीर्घसोति च कर्त्ता च मच उच्चयते बुद्धिं वेदं धृतेयैव पूर्णाक्षत्रीभिः श्रुणु धनञ्जय प्रवृत्तिम च निवृत्तिम च कार्याकार्ये भया या वेत्ति बुद्धिसा पार्थ सात्विकी यया धर्ममधर्मञ्च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिसा पार्थ राजसी अधर्मम् धर्ममिति या मन्यते तमसा वृता सर्वार्थानिपलीतां च बुद्धिसा पार्थ

च न विमुञ्चति दुर्मेधाः यदि सा पार्थकामसि सुखम् त्रियाणि त्रिविधम् शृणु मे भरतर्षभा अभ्यासाद्रमते यत्र दुःखान्तम् यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखम् सात्रिकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् यदग्रे चानुबन्धे च सुखम् मोहनमात्मनः निद्रादस्य प्रमादो तत्कामसमुदाहृतम् पृथिव्यां वा देवी देवी शुभा पुनः सत्वं प्रकृतिजं मुक्तं यदेविष्यत्रिवृगुणैः ब्राह्मण क्षत्रिय विशाम् शूद्राणा च परंतपः परमादि कवित्तानि समावक्रवय गुणैः शमोतमस्तपश्यौ च शान्तिराज्यवमेव च स्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्षं ये चाप्य पलायनम् भावश्च छात्रं कर्म स्वभावजं कृषिपौरक्ष्य वाणिज्यं वैष्यकर्म स्वभावजं परिचर्यात्मकं कर्म स्वभावजं। शूद्रस्यापि स्वभावजम् कर्मण्यभिरतः सिद्धिं यथा विन्दति तत् प्रभृतिर्भूतानाम् येन सर्वमिदं तम् स्वकर्मणा सिद्धिम् विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठिता स्वभावनियतम् कर्म कुर्वन्नाप्नोति किल्बिषम् सहजम् कर्म कौन्तेय सदोषमपि न त्यजे सर्वारम्भाणि दोषेण धूमेनाग्निर्वामृताः दो सर्वत्र ृह नैष्कर्म्यसिद्धिम् परम सन्न्यासेनाधिगच्छति सिद्धिप्राप्तो यथा ब्रह्म तथाप्नोति बोधमे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादिषयान् स्यत्वा, रागद्वेषौ युतस्य च विविक्तसेवी यतवाकायमानसः, कायमानसः ज्ञानयोगपरो नित्यं वैराग्यं समपाश्रितः अहङ्कारं बलं दर्पम् कामं क्रोधं परिग्रहम् विमुच्य निर्मः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काक्षति सर्वेषु भूतेषु वराम् भक्त्या मामपि जानाति या वा तत्त्वतः ततो माम् तत्त्वतो ज्ञात्वा न्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मध्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतम् परमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मन्त्वरः बुद्धियोगमुपाश्रित्य चित्तसतम् भव मच्चित्तसर्वदुर्गाणि ष्यसि अथ केनाहङ्कारा नोष्यसि विनश्यसे यदहङ्कारमाश्रित्य न योज्य इति मन्यसे सर्वभावेन भारत तत्र सात्पराम् शान्तिम् स्थानम् प्राप्स्यति शाश्वतम् इति ते ज्ञानमाख्यातम् यथे चिरदा कुरु सर्वपुरुषतमम् भूयः मे परमम् वचः इष्टोऽसि मे दृढमिति क्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां मामे वैश्यसि सत्यं ते प्रथिदानेऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहम् त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा तपस्काय नाभक्ताय ना कदाचना नदा युसूष्यति पाज्यम् नचमात्वव्यस्य यति यैमनं पायमं गुरियम मद्भवतेशभिदास्यति भक्तिमैवा मामे वैश्यस्य संशयः नगतस्मान मनुषेशो कश्चिन्ने प्रियकृतमः भविता न तस्मा अन्यप्रियकरो भुवि अद्य शरे धर्मं यमान् धर्मम् संवादमावयोः ज्ञानयज्ञेन ना तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि लोकान् पुण्या पुण्यकर्मणा कश्चिदेन क्षुरम् पाकेण चेतसा कश्चिदज्ञानोहश्चे धनञ्जया अर्जुन उवाच नष्टो मोह सुरप्रसादानयाक्षुरासन्देहः करिष्येवनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पाठस्य च महात्मनः संवादमिद्भुतं व्यासप्रसादात् श्रुतवान् एतद्गु्यमहं परम् योगं योगेश्वरा कृष्णा साक्षात् कथय तत् स्वयम् संस्कृत्या संवादमिममद्भुतम् केशवार्जुनयो पुण्यं पश्यामि च मुर्मुः संस्कृत्य संस्कृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् पश्यामि च पुनः पुनः योगेश्वर कृष्णः यत्र पाथो धनुरः तत्र श्रीमेव ध्रुवाणी ॐ नीमद्भगवद्गीतासु उपनिषत् सर्वे सन्तु निरा